श्रीमद्भागवतं चतुर्थस्कन्धः अध एकविंशोऽध्यायः 47 श्लोकम् हिरण्यकशिपुश्चापि भगवन्निन्दया तमः विविक्षोरद्यगाच्छूनो प्रह्लादस्यानुभावतः वीरवर्यभिदप्रीत्या क्षमा सञ्जीव शाश्वतीः यस्ये दृश्य यच्युते भक्ते सर्वलोकैकबद्धरी अहो वयं हि अद्य पवित्रकीर्ते त्वयैव नादेन मुकुन्दनादाः य उत्तमश्लोकतमस्य विष्णोः ब्रह्मण्यदेवस्य कदाङ्ग्यनक्ति नात्यद्भुतमिदं नाद तवाजीव्य अनुशासनं प्रजा अनुरागो मगता प्रकृते करुणात्मनाम् अद्य नस्तमसप्रभारस्त्वयो भाषादितप्रभो भ्राम्यतां नष्टदृष्टीनां कर्मभिर्दैव संहितैः नमो विवृत्तसत्त्वाय पुरुषाय मगीयसे यो ब्रह्मचत्रमाविश्य विवर्तितं स्वतेजसा। इति श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे एकविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।